नमो वः मीमांसा समूहे भवतां समेषां स्वागतम् अभिनन्दनं च करोमि। अद्यतनीयः चर्चनीयः विषयः वर्तते पारस्करगृह्यसूत्रदिशा पंचभूसंस्कारविधिः। होमकर्मणि अयं पंचभूसंस्कारविधिः कथं क्रियते वा के भवन्ति पंचभूसंस्काराः इति सर्वः विचारणीयः विषयः प्रतीयते। अतः मया पारस्करगृह्यसूत्रदिशा पंचभूसंस्कारविधिः उपस्थाप्यते। आदौ अहं पठामि। परिसमूह्य उपलिप्य उल्लिख्य उद्धृत्य अभुक्ष्य अग्निम् उपसमाधाय दक्षिणतो ब्रह्मासनम् आस्तीर्य प्रणीय परिस्तीर्य अर्थवत् आसाद्य पवित्रे कृत्वा प्रोक्षणीः संस्कृत्यार्थवत् प्रोक्ष्य निरूप्य आज्यम् अधिसृत्य पर्याग्नि कुर्यात्। पारस्करगृह्यसूत्रस्य द्वितीयं सूत्रम् इदमस्ति। अस्तु, किं भवति होमकर्मणि यजमानः स्वस्नातः सुप्रक्षालितपाणिपादः कर्मस्थानमागत्य प्राङ्मुखोपविश्य त्रिङ्कुशान् स्वीकृत्य परिसमूह्य संस्कारं सकरोति। अर्थात त्रिभिः दर्भैः पांशून् अपसार्य इति परिसमूह्य कथ्यते। उपलिप्य अर्थात गोमयोदकेन उपलिप्य, उल्लिख्य अर्थात स्फेयपात्रेण वा श्रुवापात्रेण त्रिः उल्लिख्य, उद्धृत्य अर्थात अनामिकांगुष्ठाभ्यां पांशून् उद्धृत्य, अभुक्ष्य अर्थात जलेन अभुक्ष्य, पुनः यज्ञ साधन भूतं श्रौतं वा स्मार्तं अग्निम् उपसमाधाय अर्थात आत्माभिमुखं कृत्वा दक्षिणतः अर्थात दक्षिण दिशि ब्रह्मणे आसनम् आस्तीर्य, पुनः प्रणीय अर्थात अग्रे प्रणीय पात्रं स्थापयित्वा, परिस्तीर्य अर्थात अग्निं परितः कुशान् आच्छाद्य अर्थवत् आसाद्य होमकर्मणि याः सामग्र्यः वर्तन्ते तासां सामग्रीणां पवित्रं विधाय पुनः पवित्रे कृत्वा अर्थात पवित्रीद्वयं निर्मीय प्रोक्षणीः संस्कृत्य अर्थात प्रोक्षणी पात्रं संस्कृत्य अर्थवत् प्रोक्ष्य, पुनः सर्वाः सामग्र्यः प्रोक्ष्य निरूप्य आज्यम् अधिसृत्य कस्मिंश्चित् पात्रे आज्यम् अधिसृत्य पर्याग्नि कुर्यात्। अर्थात ज्वलन्तम् अग्निम् आदाय आज्यं परितः पर्याग्नि कुर्यात् इत्यर्थः। अग्रे किमस्ति? श्रुवसंस्कारः। अधुना श्रुवापात्रस्य संस्कारः कथं भवति
तर्हि तृतीयं चतुर्थं पंचमं च सूत्रं निरूपितमत्र अस्ति। तृतीय सूत्रे श्रुवं प्रतप्य समृज्य अभुक्ष्य पुनः प्रतप्य निदध्यात्, अर्थात श्रुवपात्रं प्रतप्य अग्नौ श्रुवं तापयित्वा समृज्य अर्थात मार्जनं विधाय अभुक्ष्य अर्थात प्रणीता पात्र जलेन अभुक्ष्य पुनः प्रतप्य पुनः श्रुवपात्रम् अग्नौ प्रतप्य वेद्याः दक्षिण दिशि श्रुवपात्रं निदध्यात् इति। पुनः किं भवति? आज्यम् उद्वास्य, आज्यम् अर्थात घृतम् उद्वास्य उत्पूय अवेक्ष्य अर्थात आज्यं दृष्ट्वा, यतोहि आज्ये किंचित अपद्रव्यं तु नास्ति। यदि अपद्रव्यम् अस्ति तर्हि अपद्रव्यम् अपसार्य प्रोक्षणीश्च, प्रोक्षणी पात्रमस्ति, तस्य प्रोक्षणी पात्रस्य पूर्ववत् संस्कारं विधाय उपयमनांकुशान् आदाय, अर्थात सप्त कुशाः भवन्ति, तान् सप्तकुशान् आदाय समिधो अभ्याधाय, समिधा अर्थात काष्ठ निर्मित समिधा भवति, तर्हि समिधोऽभ्याधाय परीक्ष्य जुहुयात्, होम काष्ठेन भवति, अतः जुहुयात् अर्थात होमं कुर्यात् इति। एष एव विधि यत्र क्वचिद् होमः श्रोतकर्मणि वा स्मार्तकर्मणि, यदि होम विधिः अस्माभिः विधीयते तत्र अयमेव विधि वा अनेन विधिना सम्पाद्यते। अस्तु, अयं विषयः अत्रैव समाप्तः भवति। धन्यवादः। नमो नमः।